अथ त्रयोविंशोऽध्यायः श्रीसद्गुरुर्वाच कदाचित् गोपनारीणां वियोगेन जनार्दनः विविक्तदेशमासाद्य पीडितः प्रललापः गोकुलं यमुना चैव गोवर्धनगिरिं तथा बृन्दावनं निकुञ्जं च स्मृत्वा स्मृत्वा रुरोदसः नन्दं यशोदां गोपालान् गोपीश्च प्रेमतत्पराः प्रेमपूर्णां राधिकां च स्मृत्वा स्मृत्वा रुरोदसः तं विलोक्य उद्धवः कृष्णं सान्त्वयामास सादरं गोपीनां प्रेमभावं तं संस्तुवन् सुहृदां वरः तदा तत्रागतः कृष्णं नारदो मुनिसत्तमः रासलीलां दर्शयितुं प्रार्थयामास केशवं रुक्मिणी सत्यभामादि महिषीभिः यदुत्तमः गोपीभावेन युक्ताभि रासलीलां चकार सा समुद्रपुलिने तत्र नृत्यन्तीना मुरारिणा देवीनां नूपुराणां तु शुश्रुवे मधुरध्वनिः गायन्तीनां नटन्तीनां कृष्णेन सह सादरं समुद्रपुलिने रम्ये बभूव परमोत्सवः तासां मध्ये वासुदेवः शुशुभे नायकोत्तमः वैडूर्यानां मनीनां तु मध्ये मरकतं यथा तासां च तस्य कृष्णस्य पवित्रं हरिचन्दनं विशीर्णं भुवि सर्वत्र सुगन्धं सुमनोहरं गोपीचन्दनमेतद्धि गोविन्दस्य मनोरमं ललाटे धारणादेव कृष्णभक्तिरसप्रदं तदा प्रभृति तत्तीर्थं गोपीकुण्डमिति श्रुतं स्मरणात् दर्शनात् सद्यः सर्वपापविनाशनम् गोपीकुण्डस्य तीरे तु चक्रपाणिर्विराजते तच्चक्रचिह्नितं दिव्यं गोपीचन्दनमाप्नुयात् गोपीचन्दन पापघ्नाया विष्णुदेह समुद्भवा चक्रांकिता नमस्तुभ्यं धारणात् मुक्तिदो भव एवं संप्रार्थयन् नित्यं वैष्णवो भक्तिपूर्वकं धारये द्वादशाङ्गेषु गोपीचन्दनमुत्तमं सायं प्रातश्च माध्याह्ने गोपीचन्दनधारणात् नश्यन्ति सर्वपापानि सत्यमेव वदाम्यहम् ऊर्ध्वपुण्ड्रं धरेद्भक्तो गोपीचन्दनलेपनात् तस्य गात्रं मुकुन्दस्य पवित्रं मन्दिरं स्मृतम् येषां ललाटे भक्तानां दृश्यते गोपीचन्दनं तान् दृष्ट्वा वैष्णवान् मत्वा वेपन्ते यमकिङ्कराः गोपिका चन्दनालिप्तय ललाटान् भुवि मानवान् विलक्य तु सुराः सर्वे सेवन्ते श्रद्धया सदा गोविन्दो गोमती गङ्गा गोपिका चन्दनं तथा गीता च भाग्यहीनानां गकाराः पञ्चदुर्लभाः ऊर्ध्वपुण्ड्रं वैष्णवानां गोपिका चन्दनेन हि विहितं सर्वपापघ्नं वैकुण्ठपददायकम् ये कंठ लग्न तुलसी नलिनाक्ष माला
ये वा ललाट फलके लसदूर्ध्वपुण्ड्राः ये बाहुमूल परिचिन्हित शङ्खचक्राः ते वैष्णवा भुवनमाशु पवित्रयन्ति ये द्वारकादिनगरीकृत नित्यवासाः ये द्वादशी व्रत पवित्रित दिव्यगात्राः ये विष्णुमूर्ति वर चक्रशिलार्चकाश्च ते वैष्णवा भुवनमाशु पवित्रयन्ति आकण्ठपीत वर भागवतामृता ये वैकुंठ नाम परिकीर्तन लोलुपाये ये आनंद बाष्प फूलकांक्षित विग्रहाये ते वैष्णवा भुवनमाशु पवित्रयन्ति श्री हरे नमः गोपिका जीवन स्मरणम् गोविंदा गोविंदा इति श्री श्री कृष्ण प्रेमी महाप्रभु विरचिते ये दिव्य देश वैभवे प्रथम भागे गोपी चंदन महात्म्यं नाम त्रयोविंशोऽध्यायः। जय बोलो प्रेमी केंद्र सद्गुरु महाराज की जय।